हरि ओम। ओ- ओम श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः। ज्ञानकर्म संन्यासयोगः। श्रीभगवानुवाच इमौ विवस्वते योगं प्रोक्त्वा नहमव्ययम् विवस्तान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकालेन महदा योगो नष्टः परन्तप। स एवायं मयाद्येत्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा सेदि रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं पवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयाम् त्वामदौ प्रोक्त्वा निधि। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि दवसार्जुन तन्याहौ वेद सर्वाणि न त्वं वेत्त परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यथा यथा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय सतुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्पदः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागः भयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवतु कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विपाकस तस्य कर्तरामपि मां विद्या विद्या कर्तारमव्ययम्। न मां कर्माणि लिम्बन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः गुरुकर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे सुखात्। कर्मणो ह्यभिबोधव्यम् बोद्धव्यं स विकर्मणः अकर्मणश्च बोधव्यम् गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु येषु स युक्तः कृत्स्नकर्मकृत्। यस्य सर्वे समारम्भा काम समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तामहुः पण्डितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽर्जुन
विप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यथ चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरङ्गेवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यतृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते तत्सङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसा यज्ञाय चरदा कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माह्नौ ब्रह्मणाहुतं ब्रह्ममैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रातीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि सापरे आत्मसंय्य योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोक्यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतः संचितव्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुत्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वप्येते यज्ञविदः यज्ञशविदकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्ममत्सनातनं नायल्लोकोऽस्त्य यज्ञस्य कुतोऽन्यः कुरुसप्तम एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्धिदान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञानपरिसमाप्यते तद्विद्धि परिप्रणिपादेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवैयास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यतो मधुः अभिच्छेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैतांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावाल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानलब्ध्वा परं शान्तिम् असिरेणाधिगच्छति अज्ञाश्च श्रद्धधानश्च संचयात्मा विनश्यति नायल्लोकोऽस्ति न परः न सुखं
सुखं संचयात्मनः योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्न संचयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तज्ज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः चित्वैनं संशयै योगम् आतिष्ठोत्तिष्ठ भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचमोऽध्यायः। कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयस करावुभौ तयोस्ति कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न त्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरभिगम्यते। येहं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म नशिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्वविद् पश्यन् शृण्वन् स्पृशन् जिक्रन् अश्नन् गच्छन् स्वपचन् स्वचन् प्रलभन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्धन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्पसा कायेन मनसा बुद्ध्या केवलैन्द्रियार्थैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तकामकारेण फले शक्तो निपत्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं येन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नासीदात्
नासितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं तत्पुत्तयस्तत् तथात्मानः तन्निष्ठास्तत्परायणाः कष्यन्त पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनयसम्पन्ने ब्राह्मणेह विहस्तिनि सुनिसैव स्वभागे च पण्डिताः समदर्शिनः इहैव दैर्जिदः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य सा प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्य स्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुगमक्षयमश्नुते ये हि संस्पर्शजा भोः दुःखयोनय दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते कुतः शक्नोति हैव यक्षोढुं प्राक् विमोक्षणात् कर्म क्रोधोद्भवं वेगं संयुक्त स सुखी नरः योगन्धः सुगोऽन्तराराम राम तदान्तर्ज्योतिरेव यः स यो हि ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं क्षीणकल्मषाः छिन्नद्वैतां यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अपितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बाह्यान् चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सता मुक्त एव च भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं पृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे संन्यासयोगो नाम पंचमोऽध्यायः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः। आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यत् स सन्न्यासी स योगी च न निरग्निर्न शाक्रियः यं सन्न्यासमिति प्राहुः यो हन्तौ विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुष्यते योगारूढस्य तस्यैव
समः कारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्मस्वनु सज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तथोच्यते उत्थरेदात्मनात्मानं नात्मानमवसाय प्रसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेदात्मैव शत्रुवद् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णः सुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः शुभृन्मित्रार्चितासीन मध्यस्तत्वेष बन्धुषु सातुष्वपि स पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं प्रगति स्थितः एकाकी यदचित्तात्मा निराशीरपरिग्रहः चचौ देशे प्रतिष्ठाप्य स्थिरमासनम् आत्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समङ्काय शिरोग्रीवम् धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मसारिव्रते स्थितः मनः संयम्य मनः संयम्य मच्चित्तः युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमा मत्संस्थामधिगच्छति नात्यश्नदस्तु योगोऽस्ति न शैकात्मनश्चनदः शैकान्तमनस्नदः न चादिस्वप्नशीलस्य जाग्रतो नैव सार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यथा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तथा यथा दीपो निवातस्तः नेङ्गते सोपमां स्मृता योगिनो यदचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं वृद्धयोगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकै यत्तत् उत्तिग्राह्यमतीन्द्रियं वेत्ति यत्र
चैवायं स्थिलश्चलति तत्त्वतः यल्लब्ध्वा सापरल्लाभं मन्यते नातिखन्ततः यस्मिन् स्थितो न दुःखेन पुरुणाभिविशाल्यते तौ तौ विद्या दुःखसंयोगवियोगैर्योगसंज्ञितम् स निश्चयेन योगद्वयः योगो विभिन्नछेदसाः संकल्प संकल्प भगवान् कामा त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियक्रामं विनियम्य च मन्दतः शनैः शनैरुपरमे बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनः चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वचन्नयेत् प्रशान्तमनसं ह्येनं योगिनं सुगमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सतात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितौ यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि संचलत्वात् स्थिराम् संचलं हि मनः कृष्ण ब्रह्माद्धिपलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो तनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन स गृह्यते असंयमात्मना योगः दुष्प्राप इति मे मतिः पश्चात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयदि श्रद्धयो वेदः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नोभय विप्रष्टः छिन्न प्रमिव नश्यति अप्रदिष्टो महाबाहो विमूढो ब्रह्मणपदिः एतन्मे संशयं कृष्ण छेतुमर्हस्य शेषतः त्वतन्यः संशयस्यास्य चेता न ह्युपपद्यते श्रीभगवानुवाच भारत नैवेह नामुत्र विनाशस्तु
तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृताल् लोकान् उषित्वा शाश्वती समाः सुसीनां श्रीमतां केहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवदिति मताम् एदत्ति दुर्लभतरम् लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते लभते बहुर्वदेहिकम् यतते सततो भूय संसिद्धौ कुरुनन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवसो शोभिचः जिज्ञासुरभियोगस्य शब्दब्रह्मादिवर्तते प्रयतनाद्यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपश्रुभ्योऽधिको योगी ज्ञानिभ्यो विमतोऽधिकः कर्मिभ्यचाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मत्कथेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। कृष्णार्पणम्।